श्रीगणेशाय नमः। अथ श्री शनि अष्टोत्तर शतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वकारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्टफलदाय नमो नमः।
इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात् शनिदेवाय नमः। अथ श्री राहु अष्टोत्तर शतनाम स्तोत्रम्। शृणुनामानि राहोश्च सैंहिकीयो विधुन्तुदः सुरशत्रुस्तमश्चैव फणिगार्ग्यायणस्तथा सुरागुरनीलजीमूत शङ्काशश्च चतुर्भुजः खड्गखेटकधारी च वरदायकहस्तकः शूलायुधो मेघवर्णः कृष्णध्वजपताकवान् दक्षिणाशामुखरतः तीक्ष्णदंष्टधराय च शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः माषप्रियः कश्यपर्षि नन्दनो भुजगेश्वरः उल्कापातयिताशूली निधिपः कृष्णसर्पराट् विषज्वालावृतास्योर्ध शरीरोजाद्यसम्प्रदः रवीन्दुभीकरश्छाया स्वरूपी कठिनाङ्गकः द्विषच्चक्रच्छेदकोऽथ करालास्यो भयङ्करः क्रूरकर्मा तमोरूपः श्यामात्मा नीललोहितः किरीटी नीलवसनः शनिसामन्तवर्त्मगः चाण्डालवर्णोत्थासर्व्यरक्ष भवो मेषभवस्तथा शनिवत्फलदः शूरो अपसव्यगतिरेव च उपरागकरः सोमा सूर्यच्छविविमर्दकः नीलपुष्पविहारश्च ग्रहश्रेष्ठोष्टमग्रहः कबन्धमात्रदेहश्च यातुधानकुलोद्भवः गोविन्दवरपात्रं च देवजातिप्रविष्टकः क्रूरो घोरः शनिर्मित्रं शुक्रमित्रमगोचरः माने गङ्गास्नानदाता स्वगृहे प्रबलाढ्यकः सद्गृहेऽन्यबलधृत् चतुर्थे मातृनाशकः चन्द्रयुक्ते तु चण्डाल जन्मसूचक एव तु जन्मसिंहे राज्यदाता महाकायस्तथैव च जन्मकर्ता विधुरिपु मत्तको ज्ञानदश्च सः जन्मकन्या राज्यदाता जन्महानिद एव च नवमे पितृहन्ता च पंचमे शोकदायकः द्यूने कलत्रहन्ता च सप्तमे कलहप्रदः षष्ठे तु वित्तदाता च चतुर्थे वैरदायकः नवमे पापदाता च दशमे शोकदायकः आदौ यशः प्रदाता च अन्ते वैरप्रदायकः कालात्मा गोचराचारो धने चास्य ककुत्प्रदः पंचमे धिषणाशृङ्गद स्वरभानुर्बली तथा महासौख्यप्रदायी च चन्द्रवैरी च शाश्वतः सुरशत्रुः पापग्रहः शाम्भवः पूज्यकस्तथा पाटीरपूरणश्चाथ पैठीनशकुलोद्भवः दीर्घकृष्णो तनुर्विष्णु नेत्रारिर्देवदानवौ भक्तरक्षो राहुमूर्तिः सर्वाभीष्टफलप्रदः एतद् राहुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं श्रद्धया यो जपेत् नित्यं मुच्यते सर्वसङ्कटात् सर्वसम्पत्करस्तस्य
राहुरिष्टप्रदायकः राहवे नमः। अथ श्री केतु अष्टोत्तर शतनाम स्तोत्रम्। शृणुनामानि जप्यानि केतोरथ महामते। केतुः स्थूलशिराश्चैव शिरो मात्रो ध्वजाकृतिः। नवग्रहयुतः सिंहिका शुरारिगर्भसम्भवः। महाभीतिकरश्चित्र वर्णो वै पिङ्गलाक्षकः। सफलो धूम्रशङ्काशः तीक्ष्णदंष्ट्रो महोरगः। रक्तनेत्रश्चित्रकारी तीव्रकोपो महाशुरः। क्रूरकण्ठः क्रोधनिधिश्छायाग्रहविशेषकः। अन्त्यग्रहो महाशीर्षो सूर्यारिः पुष्पवद्ग्रही। वरहस्तो गदापाणिश्चित्रवस्त्रधरस्तथा चित्रध्वजपताकश्च घोरश्चित्ररथशिखी। कुलुत्थभक्षकश्चैव वैडूर्याभरणस्तथा उत्पातजनकः शुक्र मित्रं मन्दशखस्तथा। गदाधरः नाकपतिः अन्तर्वेदीश्वरस्तथा। जैमिनीगोत्रजश्चित्र गुप्तात्मा दक्षिणामुखः। मुकुन्दवरपात्रं च महासुरकुलोद्भवः। घनवर्णो लम्बदेहो मृत्युपुत्रस्तथैव च। उत्पातरूपधारी च अदृश्यः कालाग्निसन्निभः। नृपीडोग्रहकारी च सर्वोपद्रवकारकः। चित्रप्रसूतो ह्यनलः सर्वव्याधिविनाशकः। अपशव्यप्रचारी च नवमे पापदायकः। पंचमे शोकदश्चोप रागखेचर एव च। अतिपुरुषकर्मा च तुरीये सुखप्रदः। तृतीये वैरदः पाप ग्रहश्च स्फोटककारकः। प्राणनाथः पंचमे तु श्रमकारक एव च। द्वितीये स्फुटवाग्दाता विशाकुलितवक्त्रकः। कामरूपी सिंहदन्तः सत्येऽप्यनृतवानपि। चतुर्थे मातृनाशश्च नवमे पितृनाशकः। अन्त्ये वैरप्रदश्चैव सुतानन्दनबन्धकः। सर्पाक्षिजातो नङ्गश्च कर्मराश्युद्भवस्तथा। उपान्ते कीर्तिदश्चैव सप्तमे कलहप्रदः। अष्टमे व्याधिकर्ता च धने बहुसुखप्रदः। जनने रोगदश्चोर्ध्व मूर्धजो ग्रहनायकः। पापदृष्टिः खेचरश्च शाम्भवो शेषपूजितः। शाश्वतश्च नटश्चैव शुभाशुभफलप्रदः। धूम्रश्चैव सुधापायी ह्यजितो भक्तवत्सलः। सिंहासनः केतुमूर्ति रवीन्दुद्युतिनाशकः। अमरः पीडको मर्त्यो विष्णुदृष्टो सुरेश्वरः। भक्तरक्षोऽथ वैचित्र्य कपटस्यन्दनस्तथा। विचित्रफलदायी च भक्ताभीष्टफलप्रदः। एतत्केतुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं। यो भक्त्येदं जपेत् केतुर्नाम्नामष्टोत्तरं शतं। स तु केतुः प्रसादेन सर्वाभीष्टं समाप्नुयात्। श्री शनि राहु केतुदेवार्पणमस्तु।
अथ श्री शनि अष्टोत्तर शतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं
प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। शनिदेवाय नमः। अथ श्री राहु अष्टोत्तर शतनाम स्तोत्रम्। शृणुनामानि राहोश्च संहिकेयो विधुन्तुदः। सुरशत्रुस्तमश्चैव फणिगार्ग्यायणस्तथा। सुरागुरनीलजीमूत शङ्काशश्च चतुर्भुजः। खड्गखेटकधारी च वरदायकहस्तकः। शूलायुधो मेघवर्णः कृष्णध्वजपताकवान्। दक्षिणाशामुखरतः तीक्ष्णदंष्ट्रधराय च। शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः। माषप्रियः कश्यपर्षि नन्दनो भुजगेश्वरः। उल्कापातयिताशूली निधिपः कृष्णसर्पराट्। विषज्वालावृतास्योर्ध शरीरोजाद्यसम्प्रदः। रवीन्दुभीकरश्छाया स्वरूपी कठिनाङ्गकः। द्विषच्चक्रच्छेदकोऽथ करालास्यो भयङ्करः। क्रूरकर्मा तमोरूपः श्यामात्मा नीललोहितः। किरीटी नीलवसनः शनिसामन्तवर्त्मगः। चाण्डालवर्णोत्थासर्व्यरक्ष भवो मेषभवस्तथा। शनिवत्फलदः शूरो अपसव्यगतिरेव च। उपरागकरः सोमः सूर्यच्छविविमर्दकः। नीलपुष्पविहारश्च ग्रहश्रेष्ठोऽष्टमग्रहः। कबन्धमात्रदेहश्च यातुधानकुलोद्भवः। गोविन्दवरपात्रं च देवजातिप्रविष्टकः। क्रूरो घोरः शनिर्मित्रं शुक्रमित्रमगोचरः। माने गङ्गास्नानदाता स्वगृहे प्रबलाढ्यकः। सद्गृहेऽन्यबलधृत् चतुर्थे मातृनाशकः। चन्द्रयुक्ते तु चण्डाल जन्मसूचक एव तु। जन्मसिंहे राज्यदाता महाकायस्तथैव च। जन्मकर्ता विधुरिपु मत्तको ज्ञानदश्च सः। जन्मकन्या राज्यदाता जन्महानिद एव च। नवमे पितृहन्ता च पञ्चमे शोकदायकः। द्युने कलत्रहन्ता च सप्तमे कलहप्रदः। षष्ठे तु वित्तदाता च चतुर्थे वैरदायकः। नवमे पापदाता च दशमे शोकदायकः। आदौ यशः प्रदाता च अन्ते वैरप्रदायकः। कालात्मा गोचराचारो धने चास्य ककुत्प्रदः। पञ्चमे धिषणाशृङ्गद स्वरभानुर्बली तथा। महासौख्यप्रदायी च चन्द्रवैरी च शाश्वतः। सुरशत्रुः पापग्रहः शाम्भवः पूज्यकस्तथा। पाटीरपूरणश्चाथ पैठीनशकुलोद्भवः। दीर्घकृष्णो तनुर्विष्णु नेत्रारिर्देवदानवौ। भक्तरक्षो राहुमूर्तिः सर्वाभीष्टफलप्रदः। एतद् राहुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं। श्रद्धया यो जपेन्नित्यं मुच्यते सर्वसङ्कटात्। सर्वसम्पत्करस्तस्य राहुरिष्टप्रदायकः। राहवे नमः।
अथ श्री केतु अष्टोत्तर शतनाम स्तोत्रम्। शृणु नामानि जप्यानि केतोरथ महामते। केतुः स्थूलशिराश्चैव शिरो मात्रो ध्वजाकृतिः। नवग्रहयुतः सिंहिका शुरारिगर्भसम्भवः। महाभीतिकरश्चित्र वर्णो वै पिङ्गलाक्षकः। सफलो धूम्रशङ्काशः तीक्ष्णदंष्ट्रो महोरगः। रक्तनेत्रश्चित्रकारी तीव्रकोपो महाशुरः। क्रूरकण्ठः क्रोधनिधिश्छायाग्रहविशेषकः। अन्त्यग्रहो महाशीर्षो सूर्यारिः पुष्पवद्ग्रही। वरहस्तो गदापाणिश्चित्रवस्त्रधरस्तथा चित्रध्वजपताकश्च घोरश्चित्ररथशिखी। कुलुत्थभक्षकश्चैव वैडूर्याभरणस्तथा उत्पातजनकः शुक्र मित्रं मन्दशखस्तथा। गदाधरः नाकपतिः अन्तर्वेदीश्वरस्तथा। जैमिनीगोत्रजश्चित्र गुप्तात्मा दक्षिणामुखः। मुकुन्दवरपात्रं च महासुरकुलोद्भवः। घनवर्णो लम्बदेहो मृत्युपुत्रस्तथैव च। उत्पातरूपधारी च अदृश्यः कालाग्निसन्निभः। नृपीडोग्रहकारी च सर्वोपद्रवकारकः। चित्रप्रसूतो ह्यनलः सर्वव्याधिविनाशकः। अपशव्यप्रचारी च नवमे पापदायकः। पञ्चमे शोकदश्चोप रागखेचर एव च। अतिपुरुषकर्मा च तुरीये सुखप्रदः। तृतीये वैरदः पाप ग्रहश्च स्फोटककारकः। प्राणनाथः पञ्चमे तु श्रमकारक एव च। द्वितीये स्फुटवाग्दाता विशाकुलितवक्त्रकः। कामरूपी सिंहदन्तः सत्येऽप्यनृतवानपि। चतुर्थे मातृनाशश्च नवमे पितृनाशकः। अन्त्ये वैरप्रदश्चैव सुतानन्दनबन्धकः। सर्पाक्षिजातो नङ्गश्च कर्मराश्युद्भवस्तथा। उपान्ते कीर्तिदश्चैव सप्तमे कलहप्रदः। अष्टमे व्याधिकर्ता च धने बहुसुखप्रदः। जनने रोगदश्चोर्ध्व मूर्धजो ग्रहनायकः। पापदृष्टिः खेचरश्च शाम्भवो शेषपूजितः। शाश्वतश्च नटश्चैव शुभाशुभफलप्रदः। धूम्रश्चैव सुधापायी ह्यजितो भक्तवत्सलः। सिंहासनः केतुमूर्ति रवीन्दुद्युतिनाशकः। अमरः पीडको मर्त्यो विष्णुदृष्टो सुरेश्वरः। भक्तरक्षोऽथ वैचित्र्य कपटस्यन्दनस्तथा। विचित्रफलदायी च भक्ताभीष्टफलप्रदः। एतत्केतुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं। यो भक्त्येदं जपेत् केतुर्नाम्नामष्टोत्तरं शतं। स तु केतुः प्रसादेन सर्वाभीष्टं समाप्नुयात्। श्री शनि राहु केतुदेवार्पणमस्तु। अथ श्री शनि अष्टोत्तर शतनाम स्तोत्रम्।
शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतोणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वकारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्टफलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्
शनिदेवाय नमः। अथ श्री राहु अष्टोत्तर शतनाम स्तोत्रम्। शृणुनामानि राहोश्च संहिकेयो विधुन्तुदः। सुरशत्रुस्तमश्चैव फणिगार्ग्यायणस्तथा। सुरागुरनीलजीमूत शङ्काशश्च चतुर्भुजः। खड्गखेटकधारी च वरदायकहस्तकः। शूलायुधो मेघवर्णः कृष्णध्वजपताकवान्। दक्षिणाशामुखरतः तीक्ष्णदंष्टधराय च। शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः। माषप्रियः कश्यपर्षि नन्दनो भुजगेश्वरः। उल्कापातयिताशूली निधिपः कृष्णसर्पराट्। विषज्वालावृतास्योर्ध्व शरीरोजाद्यसम्प्रदः। रवीन्दुभीकरश्छाया स्वरूपी कठिनाङ्गकः। द्विषच्चक्रच्छेदकोऽथ करालास्यो भयङ्करः। क्रूरकर्मा तमोरूपः श्यामात्मा नीललोहितः। किरीटी नीलवसनः शनिसामन्तवर्त्मगः। चाण्डालवर्णोत्थासर्व्यरक्ष भवो मेषभवस्तथा। शनिवत्फलदः शूरो अपसव्यगतिरेव च। उपरागकरः सोमः सूर्यच्छविविमर्दकः। नीलपुष्पविहारश्च ग्रहश्रेष्ठोऽष्टमग्रहः। कबन्धमात्रदेहश्च यातुधानकुलोद्भवः। गोविन्दवरपात्रं च देवजातिप्रविष्टकः। क्रूरो घोरः शनिर्मित्रं शुक्रमित्रमगोचरः। माने गङ्गास्नानदाता स्वगृहे प्रबलाढ्यकः। सद्गृहेऽन्यबलधृत् चतुर्थे मातृनाशकः। चन्द्रयुक्ते तु चण्डाल जन्मसूचक एव तु। जन्मसिंहे राज्यदाता महाकायस्तथैव च। जन्मकर्ता विधुरिपु मत्तको ज्ञानदश्च सः। जन्मकन्या राज्यदाता जन्महानिद एव च। नवमे पितृहन्ता च पञ्चमे शोकदायकः। द्युने कलत्रहन्ता च सप्तमे कलहप्रदः। षष्ठे तु वित्तदाता च चतुर्थे वैरदायकः। नवमे पापदाता च दशमे शोकदायकः। आदौ यशः प्रदाता च अन्ते वैरप्रदायकः। कालात्मा गोचराचारो धने चास्य ककुत्प्रदः। पञ्चमे धिषणाशृङ्गद स्वरभानुर्बली तथा। महासौख्यप्रदायी च चन्द्रवैरी च शाश्वतः। सुरशत्रुः पापग्रहः शाम्भवः पूज्यकस्तथा। पाटीरपूरणश्चाथ पैठीनशकुलोद्भवः। दीर्घकृष्णो तनुर्विष्णु नेत्रारिर्देवदानवौ। भक्तरक्षो राहुमूर्तिः सर्वाभीष्टफलप्रदः। एतद् राहुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं। श्रद्धया यो जपेन्नित्यं मुच्यते सर्वसङ्कटात्। सर्वसम्पत्करस्तस्य राहुरिष्टप्रदायकः। राहवे नमः। अथ श्री केतु अष्टोत्तर शतनाम स्तोत्रम्।
शृणु नामानि जप्यानि केतोरथमहामते केतुः स्थूलशिराश्चैव शिरो मात्रो ध्वजाकृतिः नवग्रहयुतः सिंहिका शुरारिगर्भसम्भवः महाभीतिकरश्चित्र वर्णो वै पिङ्गलाक्षकः सफलो धूम्रशङ्काशः तीक्ष्णदंष्ट्रो महोरगः रक्तनेत्रश्चित्रकारी तीव्रकोपो महाशुरः क्रूरकण्ठः क्रोधनिधिश्छायाग्रहविशेषकः अन्त्यग्रहो महाशीर्षो सूर्यारिः पुष्पवद्ग्रही वरहस्तो गदापाणिश्चित्रवस्त्रधरस्तथा चित्रध्वजपताकश्च घोरश्चित्ररथशिखी कुलुत्थभक्षकश्चैव वैडूर्याभरणस्तथा उत्पातजनकः शुक्र मित्रं मन्दशखस्तथा गदाधरः नाकपतिः अन्तर्वेदीश्वरस्तथा जैमिनीगोत्रजश्चित्र गुप्तात्मा दक्षिणामुखः मुकुन्दवरपात्रं च महासुरकुलोद्भवः घनवर्णो लम्बदेहो मृत्युपुत्रस्तथैव च उत्पातरूपधारी च अदृश्यः कालाग्निसन्निभः नृपीडोग्रहकारी च सर्वोपद्रवकारकः चित्रप्रसूतो ह्यनलः सर्वव्याधिविनाशकः अपशव्यप्रचारी च नवमे पापदायकः पंचमे शोकदश्चोप रागखेचर एव च अतिपुरुषकर्मा च तुरीये सुखप्रदः तृतीये वैरदः पाप ग्रहश्च स्फोटककारकः प्राणनाथः पंचमे तु श्रमकारक एव च द्वितीये स्फुटवाग्दाता विशाकुलितवक्त्रकः कामरूपी सिंहदन्तः सत्येऽप्यनृतवानपि चतुर्थे मातृनाशश्च नवमे पितृनाशकः अन्त्ये वैरप्रदश्चैव सुतानन्दनबन्धकः सर्पाक्षिजातो नङ्गश्च कर्मराश्युद्भवस्तथा उपान्ते कीर्तिदश्चैव सप्तमे कलहप्रदः अष्टमे व्याधिकर्ता च धने बहुसुखप्रदः जनने रोगदश्चोर्ध्व मूर्धजो ग्रहनायकः पापदृष्टिः खेचरश्च शाम्भवो शेषपूजितः शाश्वतश्च नटश्चैव शुभाशुभफलप्रदः धूम्रश्चैव सुधापायी ह्यजितो भक्तवत्सलः सिंहासनः केतुमूर्ति रवीन्दुद्युतिनाशकः अमरः पीडको मर्त्यो विष्णुदृष्टो सुरेश्वरः भक्तरक्षोऽथ वैचित्र्य कपटस्यन्दनस्तथा विचित्रफलदायी च भक्ताभीष्टफलप्रदः एतत्केतुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं यो भक्त्येदं जपेत् केतुर्नाम्नामष्टोत्तरं शतं स तु केतुः प्रसादेन सर्वाभीष्टं समाप्नुयात्। श्री शनि राहु केतुदेवार्पणमस्तु। अथ श्री शनि अष्टोत्तर शतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने
शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वकारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्टफलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। शनिदेवाय नमः। अथ श्री राहु
अष्टोत्तरशतनाम स्तोत्रम्। शृणु नामानि राहुश्च संहिकीयो विधुन्तुदः। सुरशत्रुस्तमश्चैव फणिगार्ग्यायणस्तथा। सुरागुरनीलजीमूत शङ्काशश्च चतुर्भुजः। खड्गखेटकधारी च वरदायकहस्तकः। शूलायुधो मेघवर्णः कृष्णध्वजपताकवान्। दक्षिणाशामुखरतः तीक्ष्णदंष्ट्रधराय च। शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः। माषप्रियः कश्यपर्षि नन्दनो भुजगेश्वरः। उल्कापातयिताशूली निधिपः कृष्णसर्पराट्। विषज्वालावृतास्यूर्ध्व शरीरोजाद्यसम्प्रदः। रवीन्दुभीकरश्छाया स्वरूपी कठिनाङ्गकः। द्विषच्चक्रच्छेदकोऽथ करालास्यो भयङ्करः। क्रूरकर्मा तमोरूपः श्यामात्मा नीललोहितः। किरीटी नीलवसनः शनिसामन्तवर्त्मगः। चाण्डालवर्णोत्थासर्व्यरक्ष भवो मेषभवस्तथा। शनिवत्फलदः शूरो अपसव्यगतिरेव च। उपरागकरः सोमा सूर्यच्छविविमर्दकः। नीलपुष्पविहारश्च ग्रहश्रेष्ठोष्टमग्रहः। कबन्धमात्रदेहश्च यातुधानकुलोद्भवः। गोविन्दवरपात्रं च देवजातिप्रविष्टकः। क्रूरो घोरः शनिर्मित्रं शुक्रमित्रमगोचरः। माने गङ्गास्नानदाता स्वगृहे प्रबलाढ्यकः। सद्गृहेऽन्यबलधृत् चतुर्थे मातृनाशकः। चन्द्रयुक्ते तु चण्डाल जन्मसूचक एव तु। जन्मसिंहे राज्यदाता महाकायस्तथैव च। जन्मकर्ता विधुरिपु मत्तको ज्ञानदश्च सः। जन्मकन्या राज्यदाता जन्महानिद एव च। नवमे पितृहन्ता च पञ्चमे शोकदायकः। द्यूने कलत्रहन्ता च सप्तमे कलहप्रदः। षष्ठे तु वित्तदाता च चतुर्थे वैरदायकः। नवमे पापदाता च दशमे शोकदायकः। आदौ यशः प्रदाता च अन्ते वैरप्रदायकः। कालात्मा गोचराचारो धने चास्य ककुत्प्रदः। पञ्चमे धिषणाशृङ्गद स्वरभानुर्बली तथा। महासौख्यप्रदायी च चन्द्रवैरी च शाश्वतः। सुरशत्रुः पापग्रहः शाम्भवः पूज्यकस्तथा। पाटीरपूरणश्चाथ पैठीनशकुलोद्भवः। दीर्घकृष्णो तनुर्विष्णु नेत्रारिर्देवदानवौ। भक्तरक्षो राहुमूर्तिः सर्वाभीष्टफलप्रदः। एतद् राहुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं। श्रद्धया यो जपेन्नित्यं मुच्यते सर्वसङ्कटात्। सर्वसम्पत्करस्तस्य राहुरिष्टप्रदायकः। राहवे नमः। अथ श्री केतु अष्टोत्तरशतनाम स्तोत्रम्। शृणु नामानि जप्यानि
केतो रथमहामते केतुः स्थूलशिराश्चैव शिरो मात्रो ध्वजाकृतिः नवग्रहयुतः सिंहिका शुरारिगर्भसम्भवः महाभीतिकरश्चित्र वर्णो वै पिङ्गलाक्षकः सफलो धूम्रशङ्काशः तीक्ष्णदंष्ट्रो महोरगः रक्तनेत्रश्चित्रकारी तीव्रकोपो महाशुरः क्रूरकण्ठः क्रोधनिधिश्छायाग्रहविशेषकः अन्त्यग्रहो महाशीर्षो सूर्यारिः पुष्पवद्ग्रही वरहस्तो गदापाणिश्चित्रवस्त्रधरस्तथा चित्रध्वजपताकश्च घोरश्चित्ररथशिखी कुलुत्थभक्षकश्चैव वैडूर्याभरणस्तथा उत्पातजनकः शुक्र मित्रं मन्दशखस्तथा गदाधरः नाकपतिः अन्तर्वेदीश्वरस्तथा जैमिनीगोत्रजश्चित्र गुप्तात्मा दक्षिणामुखः मुकुन्दवरपात्रं च महासुरकुलोद्भवः घनवर्णो लम्बदेहो मृत्युपुत्रस्तथैव च उत्पातरूपधारी च अदृश्यः कालाग्निसन्निभः नृपीडोग्रहकारी च सर्वोपद्रवकारकः चित्रप्रसूतो ह्यनलः सर्वव्याधिविनाशकः अपशव्यप्रचारी च नवमे पापदायकः पंचमे शोकदश्चोप रागखेचर एव च अतिपुरुषकर्मा च तुरीये सुखप्रदः तृतीये वैरदः पाप ग्रहश्च स्फोटककारकः प्राणनाथः पंचमे तु श्रमकारक एव च द्वितीये स्फुटवाग्दाता विशाकुलितवक्त्रकः कामरूपी सिंहदन्तः सत्येऽप्यनृतवानपि चतुर्थे मातृनाशश्च नवमे पितृनाशकः अन्त्ये वैरप्रदश्चैव सुतानन्दनबन्धकः सर्पाक्षिजातो नङ्गश्च कर्मराश्युद्भवस्तथा उपान्ते कीर्तिदश्चैव सप्तमे कलहप्रदः अष्टमे व्याधिकर्ता च धने बहुसुखप्रदः जनने रोगदश्चोर्ध्व मूर्धजो ग्रहनायकः पापदृष्टिः खेचरश्च शाम्भवो शेषपूजितः शाश्वतश्च नटश्चैव शुभाशुभफलप्रदः धूम्रश्चैव सुधापायी ह्यजितो भक्तवत्सलः सिंहासनः केतुमूर्ति रवीन्दुद्युतिनाशकः अमरः पीडको मर्त्यो विष्णुदृष्टो सुरेश्वरः भक्तरक्षोऽथ वैचित्र्य कपटस्यन्दनस्तथा विचित्रफलदायी च भक्ताभीष्टफलप्रदः एतत्केतुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं यो भक्त्येदं जपेत् केतुर्नाम्नामष्टोत्तरं शतं स तु केतुः प्रसादेन सर्वाभीष्टं समाप्नुयात्। श्री शनि राहु केतुदेवार्पणमस्तु। अथ श्री शनि अष्टोत्तर शतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय
सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतोणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वकारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्टफलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। शनिदेवाय नमः। अथ श्री राहु अष्टोत्तर शतनाम स्तोत्रम्।
शृणुनामानि राहुश्च संहिकेयो विधुन्तुदः सुरशत्रुस्तमश्चैव फणिगार्ग्यायणस्तथा सुरागुरनीलजीमूत शङ्काशश्च चतुर्भुजः खड्गखेटकधारी च वरदायकहस्तकः शूलायुधो मेघवर्णः कृष्णध्वजपताकवान् दक्षिणाशामुखरतः तीक्ष्णदंष्टधराय च शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः माशप्रियः कश्यपर्षि नन्दनो भुजगेश्वरः उल्कापातयिताशूली निधिपः कृष्णसर्पराट् विषज्वालावृतास्योर्ध शरीरोजाद्यसम्प्रदः रवीन्दुभीकरश्छाया स्वरूपी कठिनाङ्गकः द्विषच्चक्रच्छेदकोऽथ करालास्यो भयङ्करः क्रूरकर्मा तमोरूपः श्यामात्मा नीललोहितः किरीटी नीलवसनः शनिशामन्तवर्त्मगः चाण्डालवर्णोत्थासर्व्यरक्ष भवो मेषभवस्तथा शनिवत्फलदः शूरो अपशव्यगतिरेव च उपरागकरः सोमा सूर्यच्छविविमर्दकः नीलपुष्पविहारश्च ग्रहश्रेष्ठोष्टमग्रहः कबन्धमात्रदेहश्च यातुधानकुलोद्भवः गोविन्दवरपात्रं च देवजातिप्रविष्टकः क्रूरो घोरः शनिर्मित्रं शुक्रमित्रमगोचरः माने गङ्गास्नानदाता स्वगृहे प्रबलाढ्यकः सद्गृहेऽन्यबलधृत् चतुर्थे मातृनाशकः चन्द्रयुक्ते तु चण्डाल जन्मसूचक एव तु जन्मसिंहे राज्यदाता महाकायस्तथैव च जन्मकर्ता विधुरिपु मत्तको ज्ञानदश्च सः जन्मकन्या राज्यदाता जन्महानिद एव च नवमे पितृहन्ता च पञ्चमे शोकदायकः द्यूने कलत्रहन्ता च सप्तमे कलहप्रदः षष्ठे तु वित्तदाता च चतुर्थे वैरदायकः नवमे पापदाता च दशमे शोकदायकः आदौ यशः प्रदाता च अन्ते वैरप्रदायकः कालात्मा गोचराचारो धने चास्य ककुत्प्रदः पञ्चमे धिषणाशृङ्गद स्वरभानुर्बली तथा महासौख्यप्रदायी च चन्द्रवैरी च शाश्वतः सुरशत्रुः पापग्रहः शाम्भवः पूज्यकस्तथा पाटीरपूरणश्चाथ पैठीनशकुलोद्भवः दीर्घकृष्णो तनुर्विष्णु नेत्रारिर्देवदानवौ भक्तरक्षो राहुमूर्तिः सर्वाभीष्टफलप्रदः एतद् राहुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं श्रद्धया यो जपेन्नित्यं मुच्यते सर्वसङ्कटात् सर्वसम्पत्करस्तस्य राहुरिष्टप्रदायकः राहवे नमः। अथ श्री केतु अष्टोत्तरशतनाम स्तोत्रम्। शृणुनामानि जप्यानि केतोरथ महामते केतुः स्थूलशिराश्चैव
शिरो मात्रो ध्वजाकृतिः नवग्रहयुतः सिंहिका शुरारिगर्भसम्भवः महाभीतिकरश्चित्र वर्णो वै पिङ्गलाक्षकः सफलो धूम्रशङ्काशः तीक्ष्णदंष्ट्रो महोरगः रक्तनेत्रश्चित्रकारी तीव्रकोपो महाशुरः क्रूरकण्ठः क्रोधनिधिश्छायाग्रहविशेषकः अन्त्यग्रहो महाशीर्षो सूर्यारिः पुष्पवद्ग्रही वरहस्तो गदापाणिश्चित्रवस्त्रधरस्तथा चित्रध्वजपताकश्च घोरश्चित्ररथशिखी कुलुत्थभक्षकश्चैव वैडूर्याभरणस्तथा उत्पातजनकः शुक्र मित्रं मन्दशखस्तथा गदाधरः नाकपतिः अन्तर्वेदीश्वरस्तथा जैमिनीगोत्रजश्चित्र गुप्तात्मा दक्षिणामुखः मुकुन्दवरपात्रं च महासुरकुलोद्भवः घनवर्णो लम्बदेहो मृत्युपुत्रस्तथैव च उत्पातरूपधारी च अदृश्यः कालाग्निसन्निभः नृपीडो ग्रहकारी च सर्वोपद्रवकारकः चित्रप्रसूतो ह्यनलः सर्वव्याधिविनाशकः अपशव्यप्रचारी च नवमे पापदायकः पंचमे शोकदश्चोप रागखेचर एव च अतिपुरुषकर्मा च तुरीये सुखप्रदः तृतीये वैरदः पाप ग्रहश्च स्फोटककारकः प्राणनाथः पंचमे तु श्रमकारक एव च द्वितीये स्फुटवाग्दाता विशाकुलितवक्त्रकः कामरूपी सिंहदन्तः सत्येऽप्यनृतवानपि चतुर्थे मातृनाशश्च नवमे पितृनाशकः अन्त्ये वैरप्रदश्चैव सुतानन्दनबन्धकः सर्पाक्षिजातो नङ्गश्च कर्मराश्युद्भवस्तथा उपान्ते कीर्तिदश्चैव सप्तमे कलहप्रदः अष्टमे व्याधिकर्ता च धने बहुसुखप्रदः जनने रोगदश्चोर्ध्व मूर्धजो ग्रहनायकः पापदृष्टिः खेचरश्च शाम्भवो शेषपूजितः शाश्वतश्च नटश्चैव शुभाशुभफलप्रदः धूम्रश्चैव सुधापायी ह्यजितो भक्तवत्सलः सिंहासनः केतुमूर्ति रवीन्दुद्युतिनाशकः अमरः पीडको मर्त्यो विष्णुदृष्टो सुरेश्वरः भक्तरक्षोऽथ वैचित्र्य कपटस्यन्दनस्तथा विचित्रफलदायी च भक्ताभीष्टफलप्रदः एतत्केतुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं यो भक्त्येदं जपेत् केतुर्नाम्नामष्टोत्तरं शतं स तु केतुः प्रसादेन सर्वाभीष्टं समाप्नुयात्। श्री शनि राहु केतुदेवार्पणमस्तु।